अथ द्वितीयोऽध्यायः। गुरुसुशिष्यचरितानुकथनम्। तत उत्थाय नालोक्य स्वप्ने दृष्टं द्विजोभितः ध्यात्वा व्रजन्ददर्शाग्रे दयार्द्रं योगिनं समम् अभिवाद्य सतं हर्षपुलकोद्गमशोभितः प्रेमगद्गदया वाचा वक्तुं समुपचक्रमे मातापितोपदेष्टाभिहर्ता भर्तापि मे भवान् क्वायातोऽस्ति कुतो गन्ता दिष्ट्या मेऽद्याक्षिगोचरः कालेऽनुकूले प्रतीपे नास्वैः सद्भिश्च युज्यते निस्सङ्गस्य मुमूर्षोर्मे सर्व एवाद्य वै भवान् नामधारकशर्माहं विप्रस्तप्तोऽत्र सद्गुरुं द्रष्टुकामो यने क्लेशान् मुमूर्षुरभवं प्रभो इन्द्रियोच्छोषणं शोकं कोऽपि हर्तुं न मे प्रभुः जाने त्वमेव शक्नोषि हृष्टं दृष्ट्यैव हृद्धि मे। सिद्ध उवाच योगिध्येयस्त्रिमूर्त्यात्मा यद्भक्ता भुक्तिमुक्तिगाः योऽस्ति भीमातटेऽसौ तच्छिष्यः सिद्धो धराचरः। नामधारक उवाच सद्गुरुः सोऽपि भगवानस्माकं कुलदैवतं श्रद्धा भक्त्या भजेतं मां कष्टाब्धौ मज्जयत्यहो। सिद्ध उवाच स सद्गुरुस्त्रिमूर्त्यात्मा रुष्टेष्वन्येष्वयं प्रभुः कोऽपि नास्मिन् लौकिकेऽपि नेष्टोऽस्यासीति भाति मे। संशयात्मा श्रद्दधानः क्वापि कैर्नैव गोप्यते त्रय्यात्मश्रीगुरुत्यक्तसंशयात्मेश्वरोऽत्र कः। नामधारक उवाच रुष्टेऽपि लौकिकेनेशः कोऽपीत्युक्तं वदस्व चेत् प्राग्वृत्तं चैष त्रय्यात्मा कथं मे छिन्धि संशयम्। सिद्ध उवाच पुरा निराशिषोऽप्येको बहुस्यामित्यभून्मतिः या योगनिद्रितस्यैषा विष्णोर्मायानया जगत् सृष्टं प्राङ्नाभिकमलादभवच्चतुराननः ददौ तस्मै विनीताय वेदांस्तैरसृजज्जगत् कृतं त्रेतां द्वापरं च सधर्मं व्यसृजत्कलिं वर्णाश्रमविभागेन मनुष्यस्थितिहेतवे वैराग्यज्ञानवान् सत्यः सत्यवाग् यज्ञसूत्रभृत् यज्ञसंहारधृक्त्रेता द्वापरस्तु सुशस्त्रभृत् पुण्यपापोग्रता शान्तिदया नैष्ठुर्यसंयुतः कलिस्तुलिङ्गजिह्वाभृत् कच्चरोऽसन्पिशाचवत् एकैकं यतकालं कौ प्रेरयद्विश्वहेतवे प्रयाणकाले कलये प्रोक्तां गुरुकथां शृणु। कलिरुवाच कथं यास्ये वृषपरप्रशान्तजनसेवितां भुवं श्रुत्वापि मे चेतः खिद्यतेऽङ्गं च तप्यते छेत्ताहं धर्मसेतोःशुक्कलहद्वेषतापकृत् भ्रातान्यस्त्रीस्वहर्ता मे षड्विड्भाक् प्राणवल्लभः क्षतव्रतोऽपि मे प्राणो नास्तिको धार्मिकोऽपि मे
ये स्थिता भारते वर्षे धार्मिकास्ते ममारयः गुर्वीशदेव सद्विप्रपितृधर्मपरेक्षणात् बहिर्यान्त्यसवो मेऽपि योगिज्ञानी क्षणात् क्षणात्। ब्रह्मोवाच आसुर्या सम्पदा गच्छ वशा लोका भवन्ति ते शतायुर्हि नरः कोऽपि धन्यो भूयान्नतं जहि गुर्वीशदेव सद्विप्रपितृधर्मपरो नरः त्वद्दोषैर्लिप्यते नैव गुरुभक्तो विशेषतः नाम्बुनाब्जदलं यद्वल्लिप्यते घैर्गुरुप्रियः नैव जेतुं गुरोर्भक्तं देवा अपि न शक्नुयुः। कलिरुवाच गुरुर्वरो मरेभ्योऽपि कथं वद हि यत्प्रियः केनाप्यजेय इत्येतत् प्राग्वृत्तं क्वापि चेद्वद। ब्रह्मोवाच ज्ञानं गुरुं विना न स्याद्यस्य कस्यापि निर्जराः गुरुभक्त्यैव सिद्धार्था स्युस्ततोऽप्यधिको गुरुः। पुरा गोदावरीतीरे वेदधर्मैकदा मुनिः बहुशिष्यप्रशिष्यस्तन्निष्ठां ज्ञातुमिदं जगौ तपसाक्षालितं पापं बहुप्रारब्धमस्ति मे तद्भोग्यं व्याधिरूपेण काश्यां कस्तत्र रक्षकः गलत्कुष्ठाभिभूतस्य मम दंशादिवारणैः क्षालनैरन्नदानैश्च प्रेम्णा कस्तत्र रक्षकः इति तस्य वचः श्रुत्वा तूष्णीं तस्थुर्भियाखिलाः तत्रैको दीपको नाम शिष्य ऊचेऽभिवाद्यतम् न शेषयेद्दोषशेषं मोक्षविघ्नं भवत्कृतं ममात्मनैव भोक्ष्येऽहमनुज्ञां दातुमर्हसि। गुरुरुवाच भोक्तव्यं स्वयमेवाघं नान्यद्वारेण तत्क्षयः अतः कष्टेन तद्भोक्ष्ये काश्यां शक्तोऽसि चेदव। इत्युक्तं गुरुणा श्रुत्य काशीं तेन समं ययौ कुष्ठीभूत्वापि सोऽन्धोघं बुभुजे भेज एष तं गुरुर्गलद्व्रणत्रस्तः कार्याकार्याज्ञ एव सन् प्रतीपाचरणैः शिष्यं शश्वद्व्यर्थं व्यताडयत् ससेवावसरे भिक्षां सेवां भिक्षाक्षणेऽपि तं ययाचेह नदप्राप्तौ नाखिद्यत सदाप्यसौ दत्तां याचितकां भिक्षां मुनिस्तद्दोषकीर्तनात् भूमौ प्रक्षिप्य रुष्टोन्नं स्वाद्वानीहीत्युवाच तं भिक्षार्थमपि गच्छन्तं निवर्त्योचे कृता न मे बिण्मूत्रोत्सर्गसंशुद्धिः क्व यास्यश्नन्ति मक्षिकाः यथोक्तं कर्तुमुद्युक्तं निवार्योचे न वेत्सि मां क्षुधाकण्ठगतप्राणं देह्यन्नं पापमेद्रुतं भुक्त्वा याचितकान्नं स कदाचित्तातपुत्रक श्रान्तोऽसि मे स्वपेत्युक्त्वा सुप्तेऽस्मिन् क्षुधितोऽब्रवीत् एवं सञ्चलितोऽप्येष भेजे खेदोनिशं गुरुं विस्मृतस्वात्मयात्रोऽपि मत्वा सर्वामरेश्वरम्।
गाङ्गाम्भो गुरुपादाम्भः साक्षाद्विश्वेश्वरं गुरुं सर्वानन्दनिधिं बुद्ध्वा मनो न क्वाप्यचोदयत्। गुरुभक्तिसुपूतो भूज्ज्ञात्वा विश्वेश्वरोऽप्यमुं प्राप्योचे वरदोऽस्मीष्टं वरं वरयतेस्तुषम्। दीपकोऽप्याह किं कार्यं वरेण गुरवस्तु मे रुक्षान्त्यै वरमिच्छन्ति यदि पृष्ट्वा वृणोमि तत्। इत्युक्त्वैत्यशशंसास्मै गुरुस्तप्तोऽब्रवीत्सतं भोगादेव क्षयं नेष्ये सेवायां मे बिभेष्यपि। तच्छ्रुत्वा स तथेत्युक्त्वा शिवमेत्याब्रवीद्वरं न गुर्वसम्मतं काङ्क्षे तच्छ्रुत्वागात्स दुर्मनाः। निर्वाणमण्डपं गत्वा प्राह विष्णुमुखामरान् चण्डो मुनिर्वेदधर्मा रुग्णस्तच्छिष्य उत्तमः। गुरुभक्तः कम्बलाश्वतरासन्नोऽस्ति दीपकः वरं दातुमगां प्रेम्णा नाददे स गुरूद्यतः। इति श्रुत्वेष वाक्यं तं द्रष्टुकामो हरिर्ययौ विष्णुर्दीपकमाहाङ्ग वरदोऽस्मि वरं वृणु। तपसाष्टाङ्गयोगैश्च सूपायैर्मननादिभिः उपवासैर्व्रतैर्योगैर्धर्मैर्गम्योऽस्मि नो नृणाम्। गुरुसद्विप्रभक्तस्य मन्मयाभ्यन्तरात्मनः निर्द्वन्द्वस्यापि साध्व्याश्च विष्णुर्दृश्योऽस्मि सर्वदा। तस्मात् कष्टेन सुभग सद्गुरुः सेवितस्त्वया तेनैव परितुष्टोऽस्मि वरं वरय मत्प्रिय। दीपक उवाच श्रीसद्गुरुर्देवदेवो यतो ज्ञानं ततोऽमृतम् अतोऽधिकं किमस्माकं भवन्ति त्वादृशावशाः। चेद्विश्वेशो यथा यातस्तथा गन्तुं न रोचते। गुरावेवाचलां भक्तिं देह्यन्यन्न वृणेद्ध्रुवम्। विष्णुरुवाच श्रद्धा भक्तिः सदा तेऽस्ति दास्येऽप्यन्यदयाचितं। दत्ता भुक्तिश्च ते मुक्तिः सत्कीर्तिस्मर्तृतापहृत्। यस्तौति सद्गुरुं भक्त्या वेदोपनिषदादिभिः तुष्टिर्मेतेन दास्यैश्च सान्निध्यं तस्य मे सदा। कालादपि भयं नास्ति कुतोऽन्यस्मात्तु सिद्धयः स्युस्तद्दास्योऽधिकं नात इत्युक्त्वान्तर्दधे हरिः। शिष्योऽपि गुरवे सर्वं शशंस स तु तत्क्षणं प्रीतः सुखाकरकरं दधौ तन्मूर्ध्नि सद्गुरुः। तेन सद्यो भवच्छिष्यो वेदाङ्गपारगः कुशलस्मर्तृतापघ्नो जीवन्मुक्तोऽखिलप्रियः। काशीप्रभावमादेष्टुं शिष्यभावं परीक्षितुं वेदधर्माभवत् कुष्ठी पापशङ्का कुतो मुनेः। इत्याद्या भूरिशो वृत्ताः कले गुरुकथा भुवि वक्तृश्रोतृमलघ्न्योतो भक्तं मा प्रेक्षगां व्रज। इत्यादिष्टः कलिर्धात्रा भुवमेत्य तथा करोत्। महिमालौकिकस्यायं
किं पुनस्त्र्यात्मसद्गुरोः तत्सात्विकीं धृतिं लब्ध्वा दृढभक्त्यैव सद्गुरुं भजन्ति कृतकृत्यास्ते भवन्ति न ससंशयाः। तस्माद्यदीच्छसि श्रेयश्रद्धया संशयं भज गुरुं नृधाम्ना क्रीडन्तं भवाब्धेः पारमेष्यसि। इति श्रीद्विसाहस्र्यां श्रीगुरुचरिते ज्ञानयोगे गुरुसुशिष्यचरितानुकथनं नाम द्वितीयः। अवधूतचिन्तन श्रीगुरुदेवदत्त।